सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्द दशकं 99 वेदस्वरूपं विष्णोर्वीर्याणि गोवा कथयतु धरनेगे कक्षरेणुन्मिमीते यस्यैवाङ्कृत्रियेण त्रिजगदमपि तं मोदते पूर्णसम्भयोऽसौ विश्वानि धत्ते प्रियमिह परमं धामदस्याभियायां दत्तत्ता यत्र माद्यन्ति अमृतरसमरन्तस्य यत्र प्रवाहः आद्यायाशेषगर्त्रे प्रतिनिमिषनवीनाय भद्रे विभूदेगे भक्तात्मा विष्णवे यः प्रतिशति कविराधीनि यज्ञार्चनादौ कृष्णात्यं जन्म यो वा मगधिगमगतो वर्णये सोऽयमेव प्रीतिपूर्णाय शोभिद्वरितमभिसरे प्राभ्यमन्ते पदं ते स्तोदारग कवीन्द्रास्तमिग खलु यथा चेतयद्वेत दैव व्यक्तं वेदस्य सारं प्रणुवद जननो भातलीला कथाभिः जानन्तश्चास्य नामान् किल सुखकराणीति सङ्कीर्तयत्वं हे विष्णो कीर्तनात्यैस्तव खलु मगध तत्त्वबोधं भजेयम् विष्णोः कर्माणि सम्पश्यत मनसि सदा यैः स धर्मान् बध्नात् यानीत्रस्यैष वृद्ध्यः प्रियसखैव च व्याधनोत्क्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशं बिभ्रेद्राजाकरूकाः कृतबहुनुतयो यच्च निर्वासयन्ते नो जातो जायमानोऽपि च समधिगत त्वन्महिं नोऽवसानं देवश्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम संशामि विष्णो तं त्वां संस्तौमि नानाविधनुति वचनैः अस्य लोकत्रयस्यापि ऊर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके आभस्पृष्ट्याधिजन्याः प्रथममयि विभो गर्भदेशे ददुस्त्वां यत्र द्वय्येव जीवाः जलशयनहरे सङ्कताैक्यमापन् तस्याजस्य प्रबोधे विनिहितमभवत् पद्ममेघं हिनाभौ दिक्पत्रं यत्किलागुः कनगधरणिभृत् कर्णिकं लोकरूपं हे लोका विष्णुरेदद्भुवनमजनयत् दन्नजानीत यूयं युष्माकं ह्यन्तरस्थं किमपि तदभरं विद्यते विष्णुरूपं नीगारप्रज्ञमाया परिवृतमनसो मोहिता नामरूपैः प्राणप्रीत्यैक्यदृप्ताश्चरतमखबाराहन्तने च मुकुन्दे मूढ्नामक्षापदानां वगसि खलु सहस्राणि सम्भूर्य विश्वं तत्प्रोत्क्रम्याभिदिष्टन् परिमितविवरे भासि चित्तान्त रेपि भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देहेन्द्रियादिष् आविष्टो ह्युत्कतत्वाम् अमृतसुखरसं चानुभुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं ददतपि च दतो निर्गतोऽनन्तशुद्ध ज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपिधा आवान् किमन्यत् स्तोगस्ते भागये वा किल भुवनतया दृश्यते त्रेयं शकल्पं
भूयिष्ठं चान्त्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते। अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्त्वं व्यक्तं चाभ्येतदेव स्फुटममृतरसाम्बोधिकल्लोलतुल्यं सर्वोत्कृष्टामभीष्टां तदिगगुणरसेनैव चित्तं हरन्ति मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां सर्वरोगात् मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां सर्वरोगात् मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां सर्वरोगात्। श्री गुरुवायूरप्पा चरणम्। हरये नमः। नारायणाखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।